अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य राष्ट्रिय शिक्षण सप्ताहस्य कर्मयोगी सप्ताह इत्येतस्य कार्यक्रमस्य कुर्यात् शुभारम्भम्। अत्र लोकप्राशासनिक सेवकानां भविष्यति क्षमता विकासः। राष्ट्रपतेः अफ्रीका देशत्रयस्य यात्रा अद्य सम्पन्ना स्यात्। तावत् राष्ट्रपतिः अद्य मलावी इति देशस्य यात्रायाः अन्तिमे दिने श्रीराधाकृष्णमन्दिरे कुर्यात् पूजाम्। महाराष्ट्रनिर्वाचनम् आलक्ष्य अमितशाहस्य आवासे मन्त्रणा समाचरिता। एकनाथ शिंदे, फडणवीस, अजित पवार इत्येते नेतारः सम्मिलिताः अभवन्। पुतिन इत्येषः उक्तवान् यत् यूक्रेन देशे स्थायी शान्ति कामयते रूसदेशः। यूक्रेन संकटम् आलक्ष्य चिन्तां प्रकटितवान् प्रधानमन्त्री नरेन्द्र मोदी। रूस देशस्य राष्ट्रपतिः उक्तवान् प्रधानमन्त्रिणे आभारः। क्रीडावार्तायां रोमाञ्चपूर्णस्थितौ प्राप्ता बंगलुरु निकष स्पर्धा। 12 सुल्तान जोहोर चषक स्पर्धायां भारतीय कनिष्ठ हॉकी दलस्य जापान दलेन भवेत् सामुख्यम्। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ली स्थिते डॉक्टर अम्बेडकर अन्ताराष्ट्रिय केन्द्रे कर्मयोगी सप्ताह इत्येतस्य राष्ट्रिय शिक्षण सप्ताहस्य शुभारम्भं कुर्यात्। मिशन कर्मयोगी इत्येतस्य आरम्भः 2020-तमवर्षस्य सेप्टेम्बर् मासे अभवत्। राष्ट्रिय शिक्षण सप्ताहः बृहत् आयोजनम् अस्ति, यस्मिन् लोकसेवकेभ्यः वैयक्तिकं संघटनात्मकं च क्षमता विकासं प्रति नवप्रेरणां दास्यति। राष्ट्रिय शिक्षण सप्ताह कार्यक्रमावधौ प्रत्येकमपि कर्मयोगी न्यूनातिन्यूनं 4 होरात्मक योग्यताधारित शिक्षायाः लक्ष्यं प्राप्तुं प्रतिबद्धः भविष्यति। सममेव अत्र मन्त्रालयाः, विभागाः, संस्थाः च क्षेत्रविशिष्ट दक्षतां वर्धयितुं संगोष्ठीनां, कार्यशालानां च आयोजनं करिष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी काजान नगरे आयोजयिष्यमाणे 16 ब्रिक्स शिखर सम्मेलने सहभागार्थम् अक्टोबर् मासस्य 22 दिनाङ्के रूस देशं प्रति प्रस्थास्यति। विदेश मन्त्रालयानुसारं प्रधानमन्त्री तत्र ब्रिक्स समूहस्य नेतृभिः अथ अन्यैः आमन्त्रितैः गणमान्यैः समं द्विपक्षीयाः मन्त्रणाः अपि समाचरिष्यति। प्रधानमन्त्रिणः एषा रूसदेशस्य यात्रा राष्ट्रपतेः व्लादिमिर् पुतिन इत्येतस्य निमन्त्रणपुरस्सरम् आयोज्यते। ब्रिक्स समूहे 9 सदस्यानां विस्तारानन्तरम् एतत् प्रथमं शिखरसम्मेलनम् अस्ति, यद्धि प्रमुख वैश्विक प्रकरणेषु चर्चार्थं नेतृभ्यः एकं महत्त्वपूर्णं मञ्चं प्रदास्यति। अवधेयं यत् ब्रिक्स शिखर सम्मेलने एतस्मिन् 24 देशानां नेतारः अथ आहत्य 22 देशानां प्रतिनिधिमण्डलं सहभागितां समाचरति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः स्वीयाफ्रीका देशस्य मालावी इत्येतस्य यात्रावधौ महत्त्वपूर्णेषु 4 ज्ञापनपत्रेषु हस्ताक्षरं कृतवती। देशद्वयेन द्विपक्षीय प्रतिनिधिमण्डलस्तरीय वार्तायाः अनन्तरं भारत-मलावीति देशयोः मध्ये कला, संस्कृति सहयोग, खेल सहयोग, युवा प्रकरण सहयोग, औषध सहयोग क्षेत्रेषु हस्ताक्षरं समाचरितम्। इतः पूर्वं राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अफ्रीका देशस्य मलावी इत्येतस्य यात्रायाः द्वितीये दिने अर्थात् गतदिने मलावीति देशस्य राष्ट्रपतिं लाजरस् चक्वेरा इत्यमुं सम्मिल्य द्विपक्षीयोपवेशनं समाचरितवती। सममेव तत्र आचरितायां प्रतिनिधिमण्डलस्तरीयवार्तायामपि उपस्थिता अभवत् राष्ट्रपतिः।
ततः प्राक् राष्ट्रपतिः काम्जू मुसोलियम इत्येतस्य समाधिस्थलम् उपेत्य मलावीति देशस्य प्रथम राष्ट्रपतये डॉक्टर हेस्टिंग्स कामुजू बांडा इत्येतस्मै श्रद्धाञ्जलिं समर्पयत्। तत्र स्थले राष्ट्रपतेः परम्परागतरीत्या स्वागतमपि समाचरितं गतम्। उपराष्ट्रपतिः जगदीप धनखड़ वर्यः अद्य एकदिवसीय यात्रामुद्दिश्य राजस्थानराज्यं गच्छति। निजयात्रावधौ उपराष्ट्रपतिः राजस्थानस्य सीकर स्थले शोभासरिया ग्रुप ऑफ इंस्टीट्यूशन्स इत्येतस्य संस्थानस्य रजतजयन्ती समारोहे मुख्यातिथित्वेन कार्यक्रमस्य अध्यक्षतां कुर्यात्। राष्ट्रीय मानवाधिकारायोगस्य स्थापनायाः 31 वर्षपूर्तिमुपलक्ष्य उपराष्ट्रपतिः जगदीप धनखड़ वर्यः गतदिने नवदिल्ली स्थिते विज्ञानभवने आयोजिते कार्यक्रमे मुख्यातिथित्वेन सम्मिलितः अभवत्। अत्रान्तरे तेन मानवाधिकारदिवसविषये चर्चा कृता अथ परेषाम् अधिकाररक्षणपरा वार्ता अपि तेन कृता। This year, the World Human Rights Day theme is equality, reducing inequalities and advancing human rights. Equality has to be understood as it is beyond definition as such. However, indisputably, at the core of equality is that all human beings are born free and equal in dignity and in rights. Religion, race, color, sex, status or other facets. नायब सिंह सैनी इत्येषः गुरुवासरे द्वितीयवारं हरियाणाप्रदेशस्य मुख्यमन्त्रिपदस्य शपथवचनं स्वीकृतवान्। शपथग्रहणानन्तरं मुख्यमन्त्री कार्यार्थं सर्वात्मना संलग्नः दरीदृष्टः। हरियाणा राज्यस्य मुख्यमन्त्रित्वेन कार्यभारं स्वीकृत्य एव नायब सिंह सैनी मन्त्रिमण्डलोपवेशने महत्वपूर्णनिर्णयान् स्वीकृतवान्। उपवेशने राज्यस्य सर्वेषु प्राशासनिकचिकित्सालयेषु दीर्घकालीन वृक्करोगिभ्यः निःशुल्कं डायलिसिस् इति विशिष्टचिकित्सासेवा उपलब्धा भविष्यति। देश में जो किडनी के पेशेंट हैं, जो हमने अपने संकल्प पत्र के अंदर भी ये संकल्प लिया था कि हमारी सरकार आएगी और हम जो किडनी के पेशेंट हैं उनका इलाज हरियाणा के सभी सरकारी हॉस्पिटल में फ्री में होगा। तो आज उस फाइल के ऊपर साइन किए हैं। हरियाणा राज्यस्य मुख्यमंत्री कृषकाणां शस्य क्रयण संबद्धं निर्णयमपि स्वीकृतवान्। प्रशासनं शस्य क्रयणं करिष्यति। अन्नदातृणः शस्य क्रयणं न्यूनतम समर्थन मूल्याधारेण प्रशासनं करिष्यति। उत्तरप्रदेशस्य विधानसभायाः 9 आसनेषु आयोजयिष्यमाणाय उपनिर्वाचनाय गतदिने अधिसूचना प्रकाशितं गता। एतेन सममेव सर्वेभ्यः 9 आसनेभ्यः नामाङ्कन प्रक्रिया अपि समारब्धा। तावत् एकतः यत्र भाजपादलेन साम्प्रतं यावत् न एकस्मै अपि आसनाय प्रत्याशिनाम घोषितमस्ति, तत्रैव समाजवादी पार्टीति दलेन अथ बहुजन समाजवादी पार्टीति दलेन कतिपय आसनेभ्यः प्रत्याशिनां नामानि घोषितानि सन्ति। अवधेयं यत् अक्टोबर मासस्य 25 दिनाङ्के तत्र नामाङ्कनपत्राणि प्रस्तोष्यन्ते, तदनु अक्टोबर मासस्य 28 दिनाङ्के नामाङ्कनपत्राणां परीक्षणमपि भविष्यति। अथ अक्टोबर मासस्य 30 दिनाङ्कं यावत् नाम प्रत्यावर्तनं कर्तुं शक्ष्यन्ते प्रत्याशिनः। राज्ये नवंबर मासस्य 13 दिनाङ्के मतदानम् अथ समाने एव मासे 23 दिनाङ्के मतगणना भविष्यति। केन्द्रीय वाणिज्योद्योग मंत्री पीयूष गोयलः नवदिल्ल्यां इंडियन चैम्बर ऑफ कॉमर्स इति भारतीय वाणिज्य संघस्य वार्षिकसत्रं सम्बोधितवान्। एतस्मिन् अवसरे पीयूष गोयलः अवदत् यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः सदैव एषः प्रयासः भवति यत् देशस्य प्रत्येकमपि नागरिकः विद्युत्, जल, स्वास्थ्य, शिक्षादयः सर्वाः मूलभूतसुविधाः प्राप्नुयुः इति।
केन्द्रीय राज्यमंत्री डॉक्टर जितेन्द्र सिंह तिरुवनन्तपुरम् इत्यत्र LNCPE इत्यत्र मन की बात इति कार्यक्रमस्य प्रश्नोत्तरी भाषण प्रतियोगितानां चतुर्थसत्रम् उद्घाटितवान्। कार्यक्रमः अयं नेहरू युवा केन्द्र संघटनम् अथ च ग्लोबल गिवर्स फाउंडेशन इत्यनयोः संयुक्तरूपेण आयोजितं गतः। कार्यक्रमं संबोधयन् डॉक्टर जितेन्द्र सिंह उक्तवान् यत् विगत 10 वर्षेषु प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे देशस्य युवभिः सम्माननं पुनः प्राप्तम्। दिल्लीस्थः वायुः पुनः एकवारं दूषितं गतः। अनेकेषु स्थलेषु वायुगुणवत्ता निम्नस्तरीया समङ्किता। तावत् हरियाणाराज्ये सस्यानाम् अपशिष्टपदार्थानां च ज्वालनं विरुध्य प्राथमिकी पञ्जीकरणादेशः ख्यापितः अस्ति। प्रियाः दर्शकाः, वार्तावल्याः अभिनवस्य अङ्कस्य प्रसारणं भवन्तः अद्य यथाशक्यं 6:30 द्रष्टुं शक्नुवन्ति। एतस्यैव अङ्कस्य पुनः प्रसारणं रविवासरे अर्थात् श्वः यथा समयं प्रातः 7:30 वीक्षितुं शक्नुवन्ति भवन्तः। सिद्धेरपि प्रथा एतत् शास्त्रीयभाषा ज्ञानं च केवलं शिक्षाक्षेत्राय सीमितं न भविष्यति, सर्वक्षेत्रेषु सीमितं भवति। एतद् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।